தசகம் 86 சால்வாதி வதக பாரத யுத்தம் ச. சால்வோ பைஷ்மி விவாகே யதுபல விஜிதः சந்திரசூடாத் விமானம் வித்தன் சௌபம் சமாயி त्वयि वसति कुरुं त्वत्पुरीमप्यपाङ्क्षीत् प्रद्युम्नस्तं निरुत्तन् निखिलयतु पटैर्हि यक्रहीतुक्रवीर्यं तस्यामाद्यं द्युमन्तं यजनि स समरः सप्तविंशत्यशान्तः। तावत्त्वं रामशाली त्वरितमुपगतः कण्ठितप्रायसैन्यं सौभेशं तं न्युरुन्ताः स च किल कथया शाङ्कमभ्रंशयन्ते। मायातातं यहिंसीत् अपि तव पुरतः तत्त्वया वीक्षणार्थं नाङ्चायित्वा कुरेहे ततिहमवमतं व्यास एवन्यहेषीत्। क्षिप्त्वा सौपं कथाचूर्णित मुदकणिकतौ मंक्षु साल्वेऽपि चक्रे नो कृत्ये तन्तवक्तः प्रसभमपि पतन् नप्यमुञ्चन् कथां ते। कौमोदक्या हतोऽसौ अपि सुकृतनीतिः शैत्यवत् प्राप शैत्यं सर्वेषापेष पूर्वं त्वयि तीर्थ मनसां मोक्षणातोऽवतारः। त्वय्यायाते तजाते किल कुरुसितसे यूतके संसतायाः क्रन्त्या याज्ञसेन्याः सगरुणमकृताः सेलमालामतन्ताम् अन्नान्तप्राप्तशर्वं षजमुनिसत्सखित द्रौपदी चिन्तितोत प्राप्तशान्तान्तमश्नन् मुनिकणमकृताः तृप्तिमन्तं वनान्ते। युद्धोद्योगेतमन्त्रे मिलितसतिवृतः फल्गुणे नत्वमेकः कौरव्ये तत्तसैन्त्यः करिपुरमकमो तौत्यकृत् पाण्डवार्तं भीष्मन् रोनातिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसतसु सिपुरीं शोपयित्वा कदोपूः। जिष्णो त्वं कृष्णसूदः खलु समरमुखे बन्धुकाते दयालुं किन्नं त्वं वीक्ष्य वीरं किमितमयि सखे नित्य एकोऽयमात्मा। कोवत्य कोत्र शन्ता ततिह वतमिपियं प्रोज्ञमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयताः दर्शयन् विश्वरूपम्। भक्तोतं सोतपीष्मे सेतपीष्मे तव तरणि परण क्षेपकृत्यैकसत्ते नित्यं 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 विभिन्नच्युत समतिकं प्राप्त सा ते सपाते निःशत्रत्वप्रतिज्ञां विजह त्रिवरं तारयन् क्रोधशाली वातावन् प्रत्राञ्जलिं तं नतशिरसमतो वीक्ष्य मोदातपाकाः। युद्धे तरोणस्य हस्ति स्थिररणपकद तेरितं वैष्णवास्त्रं वक्ष्याया तत्र चक्रस्तकितरविमखाः प्रार्थय सिन्धुराजं। नाक्यस्नाकास्त्रे कर्णमुक्ते श्रुतिमवनमयन् केवलं कृत्तमौलिं तत्रे तत्राविपातं किमिव न हि भवान् पाण्डवानामकाशी युद्धातौ तीर्थकामी सकलु हलतरो नैमिष क्षेत्रं मृञ्चन् अप्रत्युक्तायि सूत शय कृततस्तुतं तत्पते कल्पयित्वा यज्ञं नं पल्वलं पर्वणि परितलयन् स्थानतीर्थोर्तोरणान्ते सम्प्राप्तो भीमतुर्यो तनरणमशमं वीक्ष्य यात पुरीं ते संक्षुप्तत्रौपदेय श्रवणसततियं त्रौणिमेत्यत्वतुक्त्या तन्मुक्तं प्राक्ममस्त्रं समकृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत् युत्तरा कर्पमस्त्रे रक्षन्नङ्कुष्ठमात्रः किल जठरमकाः चक्रपाणिर्विभो त्वं तर्मौकं धर्मसूनोः अभिततत्तकिलं चन्द्रमृत्युस्तभीष्मः त्वां पश्यन् भक्तिपूर्णैव हि सपति ययौ निष्कल ब्रह्मपूयं संयाजातो याताव्यमेतैः त्रपिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं भवनपुरपते पाहि मां सर्वरोगात्। श्री हरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं।